Om. Yo plus apam becomes yoapam with a very subtle A. Pushpam plus Veda becomes Pushpam Veda. Dark green boxes indicate holdings. And the red bar indicates a long pause, and the light blue is a short pause. Om Yopam Pushpam Veda. Om Yopam Pushpam Veda. Pushpa Van Praja Van Pashu Man Bhavati. Pushpavan Prajavan Pashuman Bhavati. Om Pushpavan Prajavan Pashuman Bhavati. Pushpavan Prajavan Pashuman Bhavati. Chandramava Apam Pushpam. Om Chandramava Apam Pushpam. Chandramava Apam Pushpam. Pushpavan Prajavan Pashuman Bhavati. Same as previous line. Om Pushpavan Prajavan Pashuman Bhavati. Ya Evam Veda. Evam plus Veda becomes Evam Veda. Yo Apam Ayatanam Veda. Ayata Navan Bhavati. Om Ya Evam Veda. Yo Apam Ayatanam Veda. Ayatanavan Bhavati. Agnirva Apa Mayatanam. Agnirva Apa Mayatanam. Ayatanavan Bhavati is common. Om Agnirva Apa Mayatanam. Ayatanavan Bhavati. Agnirva Apa Mayatanam. Ayatanavan Bhavati. Yogne, Yo plus Agne is Yogne with a subtle A. Yogne Rayatanam. Rayatanam plus Veda is Taun Veda. Ayatanavan Bhavati. Om Yo Om Yogne Rayatanam Veda. Ayatanavan Bhavati. Yognerayatanam Veda. Ayatanavan Bhavati. Apova Agne Rayatanam. Apova Agne Rayatanam. Ayatanavan Bhavati. Om Apova Agne Rayatanam. Ayatanavan Bhavati. Om Apova Agnerayatanam. Ayatanavan Bhavati. This is the common line. Om Ya Evam Veda. Yo Apamayatanam Veda. Ayatanavan Bhavati. Then Vayurva Apa Mayatanam Ayatanavan Bhavati. Om Vayurva Apa Mayatanam Ayatanavan Bhavati. Vayurva Apa Mayatanam Ayatanavan Bhavati. Yo Vayorayatanam Veda.
यो वायोरायतनं वेद ॐ यो वायोरायतनं वेद आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायो रायतनम् आयतनवान् भवति ॐ आपो वै वायोरायतनम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति असौ not असो असो असौ sau सौ असौ वै vai वै तपन नपा मायतनम split it into different parts tapan napa मायतनम ॐ असौ वै तपन्नपामायतनम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो प्लस अमुष्य योमस्य अमुष्य यत पत better to combine yata yata and pata यो मुष् यतपत आयतनं वेद आयतनवान् भवति ॐ यो मुष् यतपत आयतनं वेद आयतनवान् भवति यो मुष् यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् ॐ आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् ॐ चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश् चन्द्रमस यश् चन्द्रमस आयतनं वेद आयतनवान् भवति ॐ यश्चन्द्रमस आयतनं वेद आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् ॐ आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति ॐ योऽपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनं
आयतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति ॐ शान्ति शान्ति शान्तिः नक्षत्राणि वा अपामायतनम् आयतनवान् भवति ॐ नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो न क्षत्राणामायतनौ NAM+V is नौ वेद नक्षत्राणामायतनौ वेद आयतनवान् भवति ॐ यो नक्षत्राणामायतनौ वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति VAI is Vai, not Ve or V, Vai. And in Bhavati, you see the green box, means there is a holding. Om Apo Vai Nakshatranamayatanam Ayatanavan Bhavati. This line is always repeated. Ya evam Veda Yo योपामायतनं वेद आयतनवान् भवति ॐ य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा पॉज अपामायतनम् आयतनवान् भवति ॐ पर्जन्यो वा अपामायतनम् आयतनवान् भवति यह plus पर becomes yaf
पर्जन्यस्यायतनं पर्जन्यस्यायतनं वेद आयतनवान् भवति। ॐ यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम्. The A is slightly longer in this case because of the apostrophe. Om आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। य एवं वेद योऽपामायतनं वेद आयतनवान् भवति। Sam plus vatsaro becomes संवत्सरो. संवत्सरो वा अपामायतनम आयतनवान् भवति। ॐ संवत्सरो वा अपामायतनम् आयतनवान् भवति. So point of attention is the low sounds in the beginning. Samvatsa, samvatsa, all three are low. Samvatsaro va. Next, yas samvatsaro, yas samvatsarasyayatanam. So this can be broken down. Sam, vat, sa, rasya, yatanam. Samvatsarasyayatanam. Or taun. Om Yas संवत्सरस्यायतनं वेद आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम्. Same word. Vat saras ya yatanam. Om apo vai संवत्सरस्यायतनम् आयतनवान् भवति। य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद pratyeva tishtati. Okay, so this is different. Yo plus apsu is yopsu. Navam pratishthhitam. Pratishthhitam. T with a dot and H. Th. Th. Thi. Thi. Veda pratyeva tishtati. Once again. Om य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति. Om Raja Dhi Rajaya. So all are low. That is the point of attention here. Raja Dhi Rajaya. Prasa Hya. HYA is Prasa Hya. Here. Prasahya. Sahine. Om. Om. Rajadhirajaya Prasahya Sahine. Om. Rajadhirajaya Prasahya Sahine. Namo Vayam plus Vai becomes Vayam Vai Shravanaya Kurmahe.
ॐ नमो वयं वै श्रवणाय कुर्महे नमो वयं वै श्रवणाय कुर्महे समे कामान् कामान् काम so this is short a काम कामाय कामान काम कामाय मह्यम just like prasahya here also मह्यम ॐ समे कामान् काम कामाय मह्यम समे कामान् काम कामाय मह्यम कामेश्वरो कामेश्वरो वैश्रवणा वैश्रवणो वैश्रवणो ददातु ॐ कामेश्वरो वैश्रवणो ददातु कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय कुबेराय वैश्रवणाय ॐ कुबेराय वैश्रवणाय कुबेराय वैश्रवणाय महाराज महाराजाय नमः महाराजाय नमः ॐ शान्ति शान्ति शान्तिः ॐ नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यम् कामेश्वरो वै श्रवणो ददातु
कुबेराय वैश्रवणाय महाराजाय नमः। ॐ शान्ति शान्ति शान्तिः।